important verses. Hare Krishna, everyone. So today we are going to start seventh canto, important verses by the blessings of Lord and Guru. So let us start. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Canto 7 is titled as Science of God. In that chapter 1, the Supreme Lord is equal to everyone. In that important shloka, 30th verse, we will start with that. Kamat, Dveshat, Bhayat, Snehat, Yatha, Bhaktya, Ishvare, Manaha, Aveshya, Tat, Agham, Hitva, Bahavaha, Tat, Gatim, Gataha. लाइन बाय लाइन जाएंगे. कामाद, द्वेषाद, भयाद, स्नेहाद, यथा भक्त्येश्वरे मनः, आवेश्य तद अगम हित्वा, बहवस्तद्गतिं गताः. दो लाइन. कामाद, द्वेषाद, भयाद, स्नेहाद, यथा भक्तेश्वरे मनः, आवेश्य तदगम हित्वा, बहवस्तद्गतिं गताः. पूरा श्लोक. कामात्, द्वेषात्, भयात्, स्नेहात्, यथा भक्तेश्वरे मनः, आवेश्य तदगम हित्वा, बहवस्तद्गतिं गताः. Translation. Many persons have attained liberation simply by thinking of Krishna with great attention and giving up sinful activities. This great attention may be due to lusty desires, inimical feelings, fear, affection, or devotional service. I shall now explain how one receives Krishna's mercy simply by concentrating one's mind upon him. ट्यून में सीखेंगे. कामाद्, द्वेषाद्, भयात्, स्नेहात्,
कामाद्वेषात् भयात् स्नेहात् यथा भक्त्येश्वरे मनः यथा भक्ति मनः यथा भक्त्येश्वरे मनः यथा भक्ति मनः आवेश्य तदगं हित्वा आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः बहवस्तद्गतिं गताः दो लाइन कामाद्वेषात् भयात् स्नेहात् यथा भक्तिश्वरे मनः कामाद्वेषात् भयात् स्नेहात् यथा भक्त्येश्वरे मनः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः पूरा श्लोक कामाद्वेषात् भयात् स्नेहात् यथा भक्त्येश्वरे मनः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः One more time. कामाद्वेषात् भयात् स्नेहात् यथा भक्त्येश्वरे मनः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः Next verse 31st. गोप्यः कामात् भयात् कंसः द्वेषात् चैद्य आदयः नृपाः सम्बन्धात् वृष्णयः स्नेहात् यूयम्
भक्त्या भक्त्या वयं वयं विभो विभो लाइन बाय लाइन गोप्य कामात् भयात् कंसः गोप्य द्वेषात् चैद्यादयो नृपाः can as well chant continuously dveshat chaidadayo nirpaha. But that word itself is big and little bit complicated. So it is better to break as dveshat. Okay. Third line. Sambandhat vrishnaya snehad यूयं भक्त्या वयं विभो दो लाइन गोप्य कामाद भयात् कंसः द्वेषात् चैद्यादयो नृपाः गोप्य कामात् भयात् संबंधात् वृष्णय स्नेहाद् यूयं भक्त्या वयं विभो टू लाइन गोप्य कामात् भयात् कंसः द्वेषात् चैद्यादयो नृपाः संबंधात् वृष्णय स्नेहाद् यूयं भक्त्या वयं विभो Translation. My dear King Yudhishthira, the gopis by their lusty desires, Kamsa by his fear, Shishupala and others kings by envy, the Yadus by their familial relationship with Krishna, you Pandavas by your great affection for Krishna, and we, the general devotees, by our devotional service, have attained the mercy of Krishna. Line by line, tune king. Gopya kamat bhayat kamsaha Gopya kamad bhayat kamsaha Veshat chaidyadayo nृपाः Veshat chaidyadayo nृपाः Sambandhat vrishnaya snehat Sambandhat vrishnaya snehat यूयं भक्त्या वयं विभो यूयं भक्त्या वयं विभो दो लाइन
गोप्यः कामात् भयात् कंसः द्वेषात् चैद्यादयो नृपाः गोप्यः कामात् भयात् कंसः द्वेषात् चैद्यादयो नृपाः सम्बन्धाद् वृष्णय स्नेहात् यूयं भक्त्या वयं विभो सम्बन्धाद् वृष्णय स्नेहात् यूयं भक्त्या वयं विभो पूरा श्लोक गोप्यः कामात् भयात् कंसः द्वेषात् चैद्यादयो नृपाः सम्बन्धात् वृष्णय स्नेहात् यूयं भक्त्या वयं विभो One more time. गोप्यः कामात् भयात् कंसः द्वेषात् चैद्यादयो नृपाः सम्बन्धात् वृष्णय स्नेहात् यूयं भक्त्या वयं विभो Next verse. Verse number 32. Katamaha api न वेनः स्यात् पंचानां पुरुषं प्रति तस्मात् केनापि उपायेन मनः कृष्णे निवेशयेत् लाइन बाय लाइन कथमोपि न वेन स्यात् वन मोर टाइम कथमोपि न वेन स्यात् पंचानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् टू लाइन कथमोपि न वेन स्यात् पंचानां पुरुषं प्रति
कथमपि न वेन पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्। तस्मात् निवेशयेन् पुरश्लोक कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्। कथमपि न वेन स्यात् पञ्चानां पुरुषं प्रति Translation: somehow or other, one must consider the form of Krishna very seriously. Then, by one of the 5 different processes mentioned above, one can return home back to Godhead. Atheists like King Vena, however, being unable to think of Krishna's form in any of these 5 ways, cannot attain salvation. Therefore, one must somehow think of Krishna, whether in a friendly way or inimically. Let us learn line by line. Katamopi na vena syat. कथमपि न Katamopi na vena syat. Panchanam purusham prati. Panchanam purusham prati. Tasmat kenapyupayena. Tasmat kenapyupayena. Manah Krishne niveshayet. Manah Krishne niveshayet. दो लाइन. कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति. कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति. तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्. तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्. पूरा श्लोक. कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्. कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन
मनः कृष्णे निवेशयेत् कथमोऽपि न वेश्येनास्यात् पुरुषं प्रति तेनाप्युपायेन मनः निवेशयेत् आज सीखा हुआ श्लोक एक बार रिवीजन करेंगे. All 3 verses from 7th canto. Chapter 1, 7.1.30. Om Namo Bhagavate Vasudevaya. No, this is revision by me. All of you only have to listen. Canto 7, Chapter 1, 7.1.30. कामाद्वेषाद् भयात् स्नेहात् यथा भक्त्येश्वरे मनः आवेश्य तदगं हित्वा बहवस्तद्गतिं गताः. 7.1.31. गोप्यः कामाद् भयात् कंसः द्वेषात् चैद्यादयो नृपाः सम्बन्धाद् वृष्णयत् स्नेहात् यूयं भक्त्या वयं विभो. 7.1.32. कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत्. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Rama, Rama Rama, Hare Hare. Rama